ॐ श्री गणेशाय नमः। अथ श्री शनैश्चर स्तवराज स्तोत्रम्। नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो शौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः। रक्षां मेतां पठेन्नित्यं शौरिर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्चयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरौ तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत। बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच। स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो। कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो। स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो। सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो। ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः। रक्षां मेतां पठेन्नित्यं सौरेर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्चयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरौ तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच। स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत शनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो। कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो। स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो। सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो। ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः। रक्षां मेतां पठेन्नित्यं सौरेर्नाम बलैर्युतं। सुखी पुत्रे चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्चयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरौ तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत शनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो। कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो। स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो। सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो। ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः। रक्षां मेतां पठेन्नित्यं सौरेर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्। नीलाञ्जनच्चयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरौ तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो। कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो। स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो। सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो। ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः। रक्षां मेतां पठेन्नित्यं सौरेर्नाम बलैर्युतं। सुखी पुत्रे चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्चयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरौ तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो। कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो। स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो। सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो। ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः। रक्षां मेतां पठेन्नित्यं सौरेर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्। महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रिया सिन्धुर्नीलाञ्जनच्चयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षां मेतां पठेन्नित्यं सौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्थो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मा विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रिया सिन्धुर्नीलाञ्जनच्चयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते सौरौ तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। श्रीभविष्यपुराणे शनैश्चरस्तवराजस्तोत्रम्। अथ श्रीशनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्रीशनैश्चरदेवता, श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। श्रीकश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्रीशनैश्चरदेवतायै नमः। हृदि श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानं। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। इति ध्यानं। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरीरिदमनोत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनोत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनोत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः। न तस्य जायते पीडा। प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनोत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनोत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरीर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ब्रह्मा उवाच। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरीरिदमनोत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरीर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ब्रह्मा उवाच। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरीरिदमनोत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कोक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरीर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं। श्रीशनैश्चरार्पणमस्तु। अथ श्रीशनिमङ्गलस्तोत्रम्। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुष्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ मनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुष्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ मनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुष्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ मनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुष्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। यत्पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ मनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः। स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः। स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुष्यासनः। षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्या सदा मङ्गलम्। आवाहनं न जानामि न जानामि विसर्जनं। पूजां नैव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। यत्पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टाप्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ मनया पूजया शनैश्चरः प्रीयताम्। ॐ मन्दाय नमः। ॐ घटनाथाय नमः। ॐ शनैश्चराय नमः। ॐ शान्तिः। ॐ शान्तिः। ॐ शान्तिः। श्रीशनिमङ्गलस्तोत्रं शनैश्चरार्पणमस्तु।